श्री ललिता महात्रिपुरसुन्दर्यै नमः। शिवस्य ध्यायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणुन्तुं स्तोतुं वा कथमकृतन्यप्रभवति। तनीयांसुं पांसुं तव चरणपङ्के विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलान्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुध्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्य स्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणाः त्वमेका नैवासि प्रकटितवराभीत्य विनया। भयात्रातुं धातुं फलमपि च वाञ्छासमधिकं नीलोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरदः। तदापेकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गत्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीधाम करिकलभकुम्भस्तननता परीक्षीणः मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं शृणिमपि ददानाकरतलैः पुरस्तादास्तां न पुरमदितुराहो पुरुषिका। सुधासिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिचन चिदानन्दलहरी। महिं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वादिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारसारै चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वत्वानां कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि
प्रभिन्नाभिशम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुधलकलास्रत्रिवलया त्रिरेकाभिः सार्धं तव चरणकोणापरिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रां कल्पन्ते कदमपि विरिञ्चि प्रभुतया यदा लोकौस्तुक्यात् अमरललनायान्ति मनसा तपोभिदृष्पापमपि गिरिससायुज्य पदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतसः गलद्वेणीबन्धाः कुचकलशविस्रस्य सिचया हठात्रुट्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ षट्पञ्च द्विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन् मनसि च चतुष्षष्टिरिति ये मयूकास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणा स्फटिकघटिका पुस्तककरां सगुर्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीराद्राक्ष मधुरीणा पणितयः कवीन्द्राणां चेत कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चि प्रेयस्य तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वचोन्यादिस्तां सहजननि संचिन्तयति यः सकर्ता काव्यानां महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नानां स्मरति यः भवं त्रस्य वनहरिणशालीननयनाः सहोर्वस्यावस्य कति न गीर्वाणगुणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्य दददो हरार्धं ध्यायेद्यो हरमहिषिते मन्मदकलां ससज्जा संक्षोभं नयति वनिता इत्यति लघु त्रिलोकीमप्यासु भ्रमयति रविइन्दुस्तनयुगां किरन्ती मङ्गेभ्य किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते मूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्तादिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेका तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलां तव कलां महापद्माटव्यां मृदितमलमायेन मनसः महन्तः पश्यन्तो ददति परमाह्लादलहरीं
भवानी त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया कृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतद्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं जगस्तुते दाता हरिरवतिरुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगुह्णाति च शिवा तवाज्ञामालम्ब्य क्षणचलितयो भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि तत्पादोह्वहनमणिपीठस्य निकटे अहेते स्वस्वन् मुकुलितकरोल्वं समकुटाः विरिञ्ची पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्त्री माहेन्द्रि विततरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति तत्पतिरसो जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमशनाद्याविधिः मप्संवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्याय सव भवतु यन्मे विलसितं सुधामप्यस्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे निधिशदधियाज्याकर करालं यत्श्वेलं कबति सवता कालकलना न शम्भो तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरकैटबभिधा कठोरे कोटीरे स्खलसि जहि जम्बारिमकुटं प्रणम्रे श्वेतेषु प्रसभमुभया तस्य भवनं भवस्यभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभि गुणिभिः अणिमाद्याभिरमराम् शिवे नित्ये त्वामहमिति सदा भावयति यः किमाचर्यं तस्य त्रिनयनसमृद्धिं तृणयतः महासंवर्ताग्नि विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रै सकलमतिसन्धाय भुवनं स्थितः तत्तः सिद्धि प्रसव परतन्त्रै पशुपतिः पुनः स्वनिर्बन्धादखिल पुरुषार्थैकघटनां स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदं शिवशक्तिकाम क्षितिरदरविस्वीतकिरणः स्मरोऽहं सश्चक्र च परामारहरया हमीहृल्लेखाभि शिशुभिरवसाने सुघटिताः भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनोः
निदायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां धन्तामणिगुणनिबद्धाक्षरयाः शिवाग्नौ जुह्वन्त सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषाशेषि तयमुभयसाधारणतया स्थितः सम्बुन्धो वां समरसपरानन्दपरयोः मनस्त्वं यो मत्वं मरुदसि मरुत्सारतीरसि तमापस्त्वं भूमिस्त्वमयि परिणताय न हि परं त्वमेवास्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोकान्त्या यान्त्या शशिकिरणसारूप्यसरणे उदन्तर्ध्वान्त विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमतिमहतां मानसचरां यदालापादष्टादशगुणितविद्यापरिणति यदा दत्ते दोषात् गुणमखिलमद्यपयैवां तव स्वादिष्टाने हुतवहमदिष्टाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महती क्रोधकलिते दयार्धाया दृष्टि शिशिरमुपचारं रचयति तटित्वञ्चं शक्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्देन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनाताभ्यां जज्ञे जनकजननी मज्जगदितं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायच्छूर्णं शबलं चन्द्रशकलं धनुष्यौनासीरं किबति निबध्नाति दिशणां धुनोतु ध्वान्तं न स्तुलितदलितेन्दीवरवनं घनस्निग्धचक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसो वसन्त्यस्मिन्मन्ये बलवदनवाटी विटपिनां तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवाहस्तोत सरणिरिव सीमन्तसरणी वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरा द्विषामृन्दैर्बन्धीकृतमिव वीणार्ककिरणम् अराळै स्वाभाव्य
दलिकलभसश्रीबिरलकैः परीतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहाः ललाटं लावण्यदुतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशेखलं विपर्यासन्यास दुभयमपि सम्भूय च मिदि सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भृग्ने किञ्चित् भुवनभयभङ्गव्यसननीं त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सौवेतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च प्रगयति निगूढान्तरमु मे अहस्सूते सौव्यं तव नयनमर्कतयां त्रियामं वामं ते सृजति रजनीनायकतयां तृतीया ते दृष्टि दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्या दिवसनिशयोरन्तरचरीं विशाला कल्याणि स्फुटरुचि अयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ति दृष्टिस्ते बहुनगरविस्तारविजयां ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भ स्थगपकमकरन्दैकरसिकं कटाक्षौ व्यक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा नवरसास्वादानतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणं शिवे शृङ्गारार्धा तदितरजने कुस्तनपरा सरोषा गङ्गायां चरिते विस्मयवती हराहीभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्बे त्वं चित्त प्रसमरसहृद्रावणपले इमे नेत्रे गोत्रादरपति कुलोत्तं सकलिके तवा कर्णा कृष्ण स्मरशरविलासं कलयतः विभक्त्यचैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रिदयमिदमीशानदयिते पुनःस्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजस्वस्तं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपतिपराधीनहृदये दयामित्रैर्नेत्रै अरुणधवलश्यामरुचिः न दशोणो गङ्गा तनङ्गमये तृयमयं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये तदुन्मेषज्जातं जगदिदमशेषं प्रलयतः परित्रातुं सिङ्के परिहृत्य निमेषस्तव दृशा तवापर्णे कर्णे जपनयनपै शून्यचकिताः निलीयन्ते तोये नियतमनिमेषस्य परिकाः इयञ्च श्रीर्बद्धचदपुटकवाट कुवलयं जहाति प्रत्यूषे निशिच विघटय्य प्रविशति
दृशाद्रागीयस्य दरदलितनीलोत्पलरुचां दनीयां दपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यथा वने वा हर्मे वा समकरनिपातो हिमकरः अराळन्ते पालीयुगल मगराजन्यतनये न केशामादत्ते कुसुमशरकोदण्डकुतुकं तिरच्छीनो यत्र श्रवणपदमुल्यङ्गविलसन् अपाङ्गव्यासङ्ग दिशति सरसन्धानदिषणां स्फुरद्गङ्गाभोग प्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मदरदं यमारुह्य यवनिरदमर्केन्दुचरणं महावीरो मारः प्रमदपतये सज्जितवते सरस्वत्या सूक्ति अमृतलहरी कुशलहरी पिबन्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघ चलितशिरसा साधुवचने तदीयाराह्यारै प्रतिवचनमाचष्ट इव ते असौ नाशावंश तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयो फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्त शिशिरकरनिःश्वासगलितं समुद्र्यायत्तासा बहिरपि समुक्ता मणिधरा प्रकृत्या रक्ताय तव सुदतिदञ्चदरुचे प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बं प्रतिफलनरागादरुणिमं तुलामाजारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासि अतिरसतया चञ्चुजडिमा अतस्ते सीतांसो अमृतलहरीमाम्लरुचयां पिबन्ति स्वच्छन्दं निसि निसि भृजं काञ्जिकदया अविश्रान्तं पच्युर्गुणगणकदाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदाग्रासीनाय स्फटिकदृशदच्च विमयीं सरस्वत्या मूर्ति परिणमति माणिक्यवपुषा रणे जित्वा दैत्य नपहृतशिरस्रैकवचिभिर्तै चण्डांस त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रै शशिविशदकर्पूरशकलाः विलीयन्ते माता तव वदनताम्बूलकबलाः विपञ्चा गायन्ति विविधमपदानं पशुपते त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयै माधुर्यै अपलपिततन्त्रीकलरवां निजां वीणां वाणि निचुलयति चोलेन निभृतां कराग्रेण स्पृष्टं तुहिनगिरिणावस्तलतया गिरिसेनोदस्तं मुहुरधरपानाकुलतया कराग्राह्यं शम्भो मुखमुकुरवृन्तं गिरिसुदे कदांकारं ब्रूम तव चुबुकमौपम्यरहितं भुजा विवाह
करतन्येतृलयितुं रावार परिवहति सारस्वतमिव दयावत्यादत्तं द्रविडशिशुरास्वादतवयत् कवीनां प्रौढानामजनिकमनीयकवयतः हरक्रोधाज्वालावलिभिः वलीडेन वपुषा गभीरे तेनाभिसरस कृतसङ्गो मनसि जः समु कृसे मध्ये किञ्चित् जनितव यद्भाति सुविधियां विमर्जादन्योन्या कुचकलशयोरन्तरगतं तनुभूतं व्यो वृतभुजां
तद्यो